श्री परमात्मने नमः। अथ पंचमोऽध्यायः। अथातः श्रोतसां विमानं व्याख्यास्यामः इति हस्माः भगवान् आत्रेयः। यावन्तः पुरुषे मूर्तिमन्तः भावविशेषाः तावन्तः एव अस्मिन् श्रोतसां प्रकारविशेषाः। सर्वे हि भावा पुरुषे नान्तरेण श्रोतांसि अभिनिवर्तन्ते क्षयं वापि अभिगच्छन्ति। श्रोतांसि खलु परिणामम् आपद्यमानानां धातूनाम् अभिवाहिनी भवन्ति अयनार्थेन। अपि चैके श्रोतसाम् एव समुदयं पुरुषम् इच्छन्ति। सर्वगतत्वात् सर्वसरत्वाच्च दोषप्रकोपणप्रशमनानां न तु एतद् एवं यस्य हि श्रोतांसि यच्च वहन्ति यच्चावहन्ति यत्र चावस्थितानि सर्वं तत् अन्यत्तेभ्यः अतिबहुत्वात् खलु केचित् अपरिसङ्ख्येयानि आचक्षते श्रोतांसि परिसङ्ख्येयानि पुनः अन्ये। तेषां तु खलु श्रोतसां यथा स्थूलं कतिचित् प्रकारान् मूलतश्च प्रकोपविज्ञानतश्चानुव्याख्यास्यामः। ये भविष्यन्ति अलम् अनुक्तार्थज्ञानाय ज्ञानवतां विज्ञाय च विज्ञानाय च अज्ञानवतां तद्यथा प्राणोदकान्नरसरुधिर मांस मेदोस्थि मज्ज शुक्र मूत्र पूरीश स्वेदवहानीति वातपित्तश्लेष्माणां पुनः सर्वशरीरचराणां सर्वाणि श्रोतांसि अयनभूतानि। तद्वत् अतीन्द्रियाणां पुनः सत्त्वादीनां केवलं चेतनावत् शरीरमयनभूतम् अधिष्ठानभूतं च तदेतत् श्रोतसां प्रकृतिभूतत्वान्न विकारैरुपसृज्यते शरीरम्। तत्र प्राणवहानां श्रोतसां हृदयं मूलं महाश्रोतश्च प्रदुष्टानां तु खलु येषाम् इदं विशेषविज्ञानं भवति। तद्यथा अतिश्रेष्ठम् अतिबद्धं कुपीतम् अल्पाल्पम् अभीक्ष्णं वा सशब्दशूलम् उच्छ्वसन्तं दृष्ट्वा प्राणवहानि अस्य श्रोतांसि प्रदुष्टानीति विद्यात्। उदकवहानां श्रोतसां तालुमूलं क्लोम च प्रदुष्टानां तु खल्वेषाम् इदं विशेषविज्ञानं भवति। तद्यथा जिह्वा तालु ओष्ठ कण्ठ क्लोम शोषं पिपासां च अतिप्रवृद्धां दृष्ट्वोदकवहानि अस्य श्रोतांसि प्रदुष्टानीति विद्यात्। अन्नवहानां श्रोतसाम् आमाशयो मूलं वामं च पार्श्वं प्रदुष्टानां तु खल्वेषाम् इदं विशेषविज्ञानं भवति। तद्यथा अनन्नाभिलषणम् अरोचकविपाकौ छर्दिं च दृष्ट्वा अन्नवहानि अस्य श्रोतांसि प्रदुष्टानीति विद्यात्। रसवहानां श्रोतसां हृदयं मूलं दश च धमन्यः शोणितवहानां श्रोतसां यकृन्मूलं प्लीहा च मांसवहानां च श्रोतसां स्नायुः मूलं त्वक् च मेदोवहानां श्रोतसां वृक्कौ मूलं वपावहनं च अस्थिवहानां श्रोतसां मेदो मूलं जघनं च मज्जवहानां श्रोतसाम् अस्थिनि मूलं सन्धयश्च शुक्रवहानां श्रोतसां वृषणौ मूलं शेफश्च प्रदुष्टानां तु खल्वेषां रसादिवः श्रोतसां विज्ञानान्युक्तानि विविधाशीतपीतीये यान्येव हि धातूनां प्रदोषविज्ञानानि तान्येव यथा स्वं प्रदुष्टानां धातु श्रोतसां मूत्रवहानां श्रोतसां बस्तिर्मूलं वंक्षणौ च प्रदुष्टानां तु
खल्वेषाम् इदं विशेषविज्ञानं भवति। तद्यथा अतिसृष्टम् अतिबद्धं प्रकुपितम् अल्पाल्पम् अभीक्ष्णं वा बहलं सशूलं मूत्रयन्तं दृष्ट्वा मूत्रवहानि अस्य श्रोतांसि प्रदुष्टानीति विद्यात्। पुरीशवहानां श्रोतसां पक्वाशयो मूलं स्थूलगुदं च प्रदुष्टानां तु खल्वेषाम् इदं विशेषविज्ञानं भवति। तद्यथा कृच्छ्रेणाल्पाल्पं सशब्दशूलम् अतिद्रवम् अतिग्रथितम् अतिबहुचोपविशन्तं दृष्ट्वा पुरीशवहान्यस्य श्रोतांसि प्रदुष्टानीति विद्यात्। स्वेदवहानां श्रोतसां मेदो मूलं लोमकूपाश्च प्रदुष्टानां तु खल्वेषाम् इदं विशेषविज्ञानं भवति। तद्यथा अस्वेदनम् अतिस्वेदनं पारुष्यम् अतिश्लक्षणताम् अङ्गस्य परिदाहं लोमहर्षं च दृष्ट्वा स्वेदवहानि अस्य श्रोतांसि प्रदुष्टानीति विद्यात्। श्रोतांसि शिराः धमन्यः रसायन्यः रसवाहिन्यः नाड्यः पन्थानः मार्गाः शरीरच्छिद्राणि संप्रेता संवृतानि स्थानानि आशयाः निकेताश्चेति शरीरधात्ववकाशानां लक्ष्यालक्ष्याणां नामानि भवन्ति। तेषां प्रकोपात् स्थानस्थाश्चैव मार्गगाश्च शरीरधातवः प्रकोपम् आपद्यन्ते। इतरेषां प्रकोपात् इतराणि च श्रोतांसि श्रोतांस्येव धातवश्च धातून् एव प्रदूषयन्ति प्रदुष्टाः। तेषां सर्वेषाम् एव वातपित्तश्लेष्माणः प्रदुष्टा दूषयितारो भवन्ति दोषस्वभावात् इति। भवन्ति चात्र क्षयात् सन्धारणाद् रोक्षात् व्यायामात् क्षुधितस्य च प्राणवाहिनी दुष्यन्ति श्रोतांस्यन्यैश्च दारुणे औष्ण्यात् आमात् भयात् पानात् अतिशुष्कान्न सेवनात् अम्बुवाहिनी दुष्यन्ते तृष्णायाश्चातिपीडनात् अतिमात्रस्य चाकाले चाहितस्य च भोजनात् अन्नवाहिनी दुष्यन्ति वैगुण्यात् पावकस्य च गुरुशीतमतिस्निग्धम् अतिमात्रं समस्नता रसवाहिनी दुष्यन्ति चिन्त्यानां चातिचिन्तना विदाहिन्यन्नपानानि स्निग्धोष्णानि द्रवाणि च रक्तवाहिनी दुष्यन्ति भजतां चातपानलौ अभिष्यन्दीनि भोज्यानि स्थूलानि च गुरूणि च मांसवाहिनी दुष्यन्ति भुक्त्वा च स्वपतां दिवा अव्यायामाद्दिवा स्वप्नात् मेद्यानां चातिभक्षणात् मेदोवाहिनी दुष्यन्ति वारुण्याश्चातिसेवनात् व्यायामादतिसंक्षोभात् अस्नाम् अतिविघट्टनात् अस्थिवाहिनी दुष्यन्ति वातलानां च सेवनात् उत्पेशादत्यभिष्यन्दात् अभिघातात् प्रपीडनात् मज्जवाहिनी दुष्यन्ति विरुद्धानां च सेवनात् अकालयोनिगमनात् निग्रहात् अतिमैथुनात् शुक्रवाहिनी दुष्यन्ति शस्त्रशाराग्निभिस्तथा
मूत्रितोदकभक्षस्त्री सेवनान्मूत्रनिग्रहात् मूत्रवाहिनी दुष्यन्ति क्षीणस्याभिक्षतस्य च सन्धारणात् अत्यशनात् अजीर्णाद्यशनात् तथा वर्चो वाहिनी दुष्यन्ति दुर्बलाग्ने कृशस्य च व्यायामात् अतिसन्तापा शीतोष्णाक्रमस्वेवना स्वेदवाहिनी दुष्यन्ति क्रोधशोकभयैस्तथा आहारश्च विहारश्च यः स्याद्दोषगुणैः समः धातुभिर्विगुणश्चापि श्रोतसां स प्रदूषकः अतिप्रवृत्तिः सङ्गो वा शिराणां ग्रन्थयोऽपि वा विमार्गगमनं चापि श्रोतसां दुष्टिलक्षणम् स्वधातु समवर्णानि वृत्तस्थूलान्यणूनि च श्रोतांसि दीर्घाण्याकृत्या प्रतान सदृशानि च प्राणोदकान्नवाहानां दुष्टानां स्वाशिकी क्रिया कार्या तृष्णोपशमनी तथैवामप्रदोषिकी विविधाशितपीतीये रसादीनां यदौषधं रसादि श्रोतसां कुर्यात् तद्यथा स्वम् उपक्रमम् मूत्रविट्स्वेदवाहानां चिकित्सा मूत्रकृच्छ्रिकी तथा तिसारिकी कार्या तथा ज्वरचिकित्सिकी तत्र श्लोकाः त्रयोदशानां मूलानि श्रोतसां दुष्टिलक्षणम् सामान्यं नाम पर्यायः कोपनानि परस्परं दोषहेतु पृथक्त्वेन भेषजोद्देश एव च श्रोतो विमाने निर्दिष्टस्तथा चादौ विनिश्चयः केवलं विदितं यस्य शरीरं सर्वभावतः शारीरा सर्वरोगाश्च स कर्मसु न मुह्यति इत्यग्निवेश कृते तन्त्रे चरकप्रतिसंस्कृते विमानस्थाने श्रोतो विमानं नाम पञ्चमोऽध्यायः इति श्री धन्वन्तरिर्पणमस्तु।